कृत्वा सर्वं शिवं ब्रह्म नागेशः कुरुते बालानां सुखबोधाय परिभाषणं श्रीमन् सम्प्रति अस्माभिः पञ्चविंशतिः परिभाषाः पठिताः दुष्टाः पठिताः चर्चिताः सन्ति। सम्प्रति आयाति एकविंशतिया षड्विंशतिया परिभाषा स्त्री प्रत्यये चानुपसर्जनेन स्त्री प्रत्यये चानुपसर्जनेन स्त्री प्रत्यये चानुपसर्जनेन अस्याः परिभाषायाः सरलार्थो भवति यत् अनुपसर्जने स्त्री प्रत्यये तदन्त विधिर्न भवति। अनुपसर्जने स्त्री प्रत्यये स्त्री प्रत्ययः के सन्ति भवन्तः जानन्ति ये स्त्रीलिंग प्रकरणे ये स्त्री प्रत्ययान्ति ते सर्वे स्त्री प्रत्ययाः सन्ति। अतः अग्रे आसीत् प्रत्ययग्रहणे तस्य च तदन्तस्य च इति त्रयोविंशतिया इयं परिभाषा आसीत्। इमामेव परिभाषां हृदि निधाय प्रत्ययग्रहणे यस्मात् सवेतः तदादेः तदन्तस्य ग्रहणम् इमामेव परिभाषां हृदि निधाय श्रीनागेशभट्टः कथयति स्त्री प्रत्यये चानुपसर्जनेन स्त्री प्रत्यये चानुपसर्जनेन अनुपसर्जने स्त्री प्रत्यये अनुपसर्जने स्त्री प्रत्यये न नाम तदन्त विधिर्न भवति। नाम स्त्री प्रत्यये चानुपसर्जनेन स्त्री प्रत्यय अनुपसर्जने किं नाम उपसर्जनम किं नाम अनुपसर्जनम उपसर्जनम गौणम अनुपसर्जनम मुख्यम। अतः इमां परिभाषाम् अवतारयति श्रीनागेशः यथा ननु एवं परमकारीशगन्धी पुत्रः परमकारीशगन्धी पुत्रः इत्यत्र इव अतिकारीशगन्ध्या पुत्रः इत्यत्र शङ्गः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति स्यात्। अत आह यथा परमकारीशगन्धी पुत्रः गंधी पुत्र करीशस्य गन्धः करीशगन्धः करीशं नाम शुष्कं गोमयं छाणा જેને કહેવાય સુકેલા છાણાને કહેવામાં આવે કરીશ। करीशस्य गन्धः करीशगन्धः अयं षष्ठी तत्पुरुषः। तदनन्तरम् आयाति करीशगन्धस्य इव गन्धः यस्य स उपमानाच्च अत्र आयाति सप्तमी उपमान पूर्वपदस्योत्तरपदलोपश्च इत्यनेन समासे करीशगन्धः तदनन्तरम् उपमानाच्च इत्यनेन अकारस्य इकारे करीशगन्धे करीशगन्धेः अपत्यं स्त्री करीशगन्धस्य गन्धेः अपत्यं स्त्री इति विग्रहे अणियो रणार्षयोः इत्यनेन शं प्रत्ययो भवति। पुत्र करीशगन्धी
अग्रे इकारस्यापि लोपो भविष्यति यस्यति च स्थित्व विवक्षायां यङ्गश्च अतः आयाति आदिवृद्धोय अत्र अण् प्रत्यये तदनन्तरम् आदिवृद्धौ इकारस्य लोपे तदनन्तरम् आयाति यङ्गश्च अतः कारिष गन्ध्य तदनन्तरम् आयाति परमाचाशो कारिषगन्ध्या परमकारिषगन्ध्या तदनन्तरम् आयाति परमकारिषगन्ध्यायाः पुत्रः परमकारिषगन्धी पुत्रः इत्थं रूपं भवति। अत्र स्यङ्गः सम्प्रसारणं पुत्रपत्युस्तत्पुरुषे अत्र सम्प्रसारणं भविष्यति तदनन्तरं पूर्वरूपं दीर्घादिकं भविष्यति अतः रूपमिदं भविष्यति परमकारिषगन्धीपुत्रः। अवतरणे कथयति परमकारिषगन्धीपुत्रः इत्यत्र इव अतिकारिषगन्ध्याः पुत्रः अतिकारिषगन्ध्याः पुत्रः अत्रापि स्यङ्गः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इत्यनेन अत्र सम्प्रसारणं कथं न भवति सम्प्रसारणं कथं न भवति अतः कथयति षड्विंशतियां परिभाषां कथयति नागेशभट्टः स्त्रीप्रत्यये चानुपसर्जनेन अस्याः अर्थो भवति अनुपसर्जने स्त्रीप्रत्यये तदन्तविधिर्न भवति। इदम् अनुपसर्जनम् अभूत् कथं कुत्र अतिकारिषगन्ध्या पुत्रः अतिकारिषगन्ध्या पुत्रः अतिकारिषगन्ध्याम् अतिक्रान्तः अतिकारिषगन्ध्या पुत्रः अत्रापि सम्प्रसारणं कथं न भवति तर्हि कथयति स्त्रीप्रत्यये चानुपसर्जनेन। तदनन्तरं कथयति विषयसप्तमी इयं वर्तते इयं नाम प्रस्तुतायां परिभाषायां वर्तते स्त्रीप्रत्यये इति विषयसप्तमी वर्तते। अतः स्त्रीप्रत्ययानां यत्र विषयता वर्तते वा स्त्रीप्रत्ययानां यत्र विषयो वर्तते तत्र इयं परिभाषा प्रवृत्य कथयिष्यति स्त्रीप्रत्यये चानुपसर्जनेन अर्थात् स्त्रीप्रत्ययः स्त्रियं प्राधान्येन आह तत्र तदादिनियमो न यस्तु अप्राधान्येन आह तत्र तदादिनियमः अस्तु एव इत्यर्थः। यत्र प्राधान्येन स्त्रीप्रत्ययस्य अर्थस्य यत्र प्राधान्यं वर्तते तत्र तदादिनियमो न भविष्यति। यत्र अप्राधान्यं नाम उपसर्जनम् अनुपसर्जने तदादिनियमो न प्रवर्तते उपसर्जने तदादिनियमो प्रवर्तते। यथा परमकारिषगन्धी पुत्रः अनुपसर्जनस्य उदाहरणमस्ति अतिकारिषगन्ध्या पुत्रः। अतः कथयति विषयसप्तमी इयं वर्तते यः स्त्रीप्रत्ययः स्त्रियं प्राधान्येन आह तत्र तदादिनियमो न यस्तु अप्राधान्येन आह तत्र तदादिनियमः अस्ति एव इत्यर्थः। इममेव विषयम् अधिकृत्य कथयति प्रत्यासत्या यस्य समुदायस्य स्त्री
स्त्री प्रत्यांतत्वमानेयं तदर्थं प्रति अनुपसर्जनन्तम् विषय सप्तमीयं वर्तते इत्यस्यैव अर्थं विशदीकरोति नागेशभट्टः यत् प्रत्यासक्त्या यस्य समुदायस्य कः समुदायः वर्तते अत्र यथा परमकारीशगन्धी पुत्रः तदनन्तरमायाति अतिकारीशगन्ध्या पुत्रः अतिकारीशगन्ध्या पुत्रः अत्र अनुपसर्जनं वर्तते अतः तदादिनियमो न भविष्यति तदादिनियमो न भविष्यति अतः शङ्गाशानन्तरपुत्रप्रत्युष्टपुरुषे इति अतिकारीशगन्ध्या पुत्रः इत्थं रूपं भविष्यति उपसर्जने परमकारीशगन्धी पुत्रः इति रूपं भविष्यति अतः अत्र लिखितं विषयसप्तमीयं वर्तते अतः स्त्री प्रत्ययमेव अधिकृत्य तदादिनियमो न भविष्यति पुत्र अनुपसर्जने यथा कथयति प्रत्यासत्या यस्य समुदायस्य स्त्री प्रत्यांतत्वमानेयं तदर्थं प्रति अनुपसर्जत्वम् एव एतत् परिभाषा प्रवृत्तौ निमित्तम् स्त्री प्रत्ययाः न सन्ति स्त्री प्रत्ययस्य विषयो यत्र न नास्ति तत्र इयं न प्रवर्तते अतः लिखितं तदर्थं प्रति अनुपसर्जनत्वम् एव एतत् परिभाषा प्रवृत्तौ निमित्तं तेन अतिराजकुमारी राज्ञः कुमारी राजकुमारी अतिक्रान्तः राजकुमारीम् अतिक्रान्तः अत्र इत्यादौ राजकुमारी शब्दस्य अतिशब्दार्थं प्रति उपसर्जनत्वं वर्तते अतः इयं परिभाषा कुत्र न प्रवर्तते अनुपसर्जने अतः अत्र लिखितं राजकुमारी शब्दार्थस्य अतिशब्दार्थं प्रति उपसर्जनत्वेपि तदर्थं प्रति अनुपसर्जनत्वात् तदादिनियम अभावेन तदादिनियमो न भविष्यति अतः अत्र उपसर्जनत्वं वर्तते अतः गोष्ठयोरुपसर्जनस्य इत्यनेन ह्रस्वो भविष्यति अतः अत्र अतिराजकुमारी रूपमिदं स्यात्स्यति तदनन्तरम् अन्ते कथयति अतएव अत्र परिभाषायां न शास्त्रीयम् उपसर्जनत्वं नाम यथा तत्र प्रथमा निर्दिष्टं समास उपसर्जनं कुत्र निर्दिष्टं शास्त्रे नाम सूत्रे यत्र प्रथमा निर्दिष्टं वर्तते तत्र इयं न प्रवर्तते अतः शास्त्रीयस्य कश्चिदपि अत्र विषयो नास्ति अतः प्रथमा समासशास्त्रे प्रथमा निर्दिष्टं समासशास्त्रे शास्त्रे नाम सूत्रे यथा अव्ययं द्वितीया स्थितातीत चतुर्थी तदर्थार्थ इत्थं समासशास्त्राणि एतानि वर्तन्ते अतः समासशास्त्रे अव्ययम् इति प्रथमान्तं वर्तते अतः अव्ययस्य उपसर्जनं पूर्वम् इत्यादिकं भवति अत्र कथयति अतएव अत्र परिभाषायां न शास्त्रीयम् उपसर्जनत्वं शास्त्रीयस्य उपसर्जनसंज्ञा अत्र न भवति कथं प्रथमादिनिर्देशस्य अत्र कश्चिदपि विषयो न प्रवर्तते नास्ति अत्र कश्चिदपि विषयो नास्ति अतः कथयति असम्भवः शास्त्रीयम् उपसर्जनत्वम् अत्र न वर्तते किं नाम शास्त्रीयम् उपसर्जनत्वं भवद्भिः सर्वैः पठितं यत् प्रथमा निर्दिष्टं समास उपसर्जनम् इदं शास्त्रीयम् उपसर्जनं शास्त्रीयं नाम सौत्रिकं शास्त्रे भवं शास्त्रीयं सूत्रे भवं सौत्रिकम् अतः प्रथमा निर्दिष्टं पदम् एक
कस्मिन्नपि प्रयोगे न भविष्यति, अतः अत्र लिखितं वर्तते असंभवात्। अतः एव अत्र नाम अस्यां परिभाषायां न शास्त्रीयम् उपसर्जनत्वं कथम् असंभवात्। अस्याः प्रत्ययग्रहणे तस्य च तदन्तस्य च इयं परिभाषा अस्माभिः पठिता। त्रयोविंशतिया इयं परिभाषा आसीत्। प्रत्ययग्रहणे यस्मात् स विहितः तदादेः तदन्तस्य ग्रहणं इत्यस्य अपवादत्वात्। अतः अत्र अपवादो वर्तते यत् प्रत्ययग्रहणे यस्मात् स विहितः तदादेः तदन्तस्य ग्रहणं न भवति, किन्तु तदादेः तदन्तस्य ग्रहणं कुत्र भवति? अनुपसर्जनं स्त्रीप्रत्ययं विहाय। अतः इति परिभाषायाः अपवादिका इयं परिभाषा नाम स्त्रीप्रत्यये चानुपसर्जनेन। अनुपसर्जने स्त्रीप्रत्यये तदादि नियमो न भवति। तदादि नियमो भवति चेत् अतिकारीशगन्ध्या पुत्रः इति प्रयोगस्य स्थाने अतिकारीशगन्धी पुत्रः। वयं तु लक्ष्यानुसारेण स्मः। लक्ष्यम् एकं चक्षुः येषां ते लक्ष्यैकचक्षुष्काः वयं स्मः। अतः अतिकारीशगन्ध्या पुत्रः इदम् अनुपसर्जनं वर्तते। परमकारीशगन्धी पुत्रः इदम् उपसर्जनं वर्तते। अनुपसर्जने तदादि नियमो न भवति इति निषेधो अनया परिभाषया भवति। अतः प्रत्ययग्रहणे यस्मात् स विहितस्तदादेः तदन्तस्य ग्रहणम् इत्यस्य अपवादत्वात् तत् एकवाक्यतापन्नत्वाच्च अत्रापि ग्रहणपदसम्बन्धेन स्त्रीप्रत्यय सामान्यग्रहणे तद्विशेषग्रहणे च प्रवृत्तिः। अतः इयम् अग्रे लिखितम् इयं विषयसप्तमी वर्तते। विषयसप्तमी वर्तते। अतः विषयसप्तमी नाम स्त्रीप्रत्ययानां यत्र विषयः वर्तते तत्रैव इयं प्रवर्तते। अतः स्त्रीप्रत्यये इति सप्तमी विषयसप्तमी वर्तते। स्त्रीप्रत्यय विषयं विहाय इयं न प्रवर्तते। अतः स्त्रीविषयात्मिका अत्र सप्तमी वर्तते का स्त्रीप्रत्यये। अतः अत्र लिखितं वर्तते स्त्रीप्रत्यये सामान्यग्रहणे तद्विशेषग्रहणे च प्रवृत्तिः न तु स्त्रीप्रत्यय अस्त्रीप्रत्ययग्रहणे तत्र न प्रवर्तते। ध्वनितं च इदम् अर्थवत् इति सूत्रे भाष्ये इत्थं च वाचनिकीयं परिभाषा वर्तते। वचनरूपा इयं वर्तते। अतः वाचनिकी एव संगः संप्रसारणं पुत्रपत्योस्तत्पुरुषे इति भाष्ये इयं स्पष्टा। इत्थम् इमां परिभाषाम् अत्र श्रीनागेशभट्टः समाप्नोति। श्रीनागेशभट्टः अत्र समाप्नोति। ममापि कथनम् इदं वर्तते यत् स्त्रीप्रत्यये चानुपसर्जनेन अनुपसर्जने स्त्रीप्रत्यये तदादि नियमो न भविष्यति। अतः अत्रैव लिखितम् आसीत् यत् यस्मात् प्रत्यय विधिस्तदादि प्रत्यङ्गं प्रत्ययग्रहणे यस्मात् स विहितस्तदादेः तदन्तस्य ग्रहणम्। अत्र एकपदानाम् एकवाक्यता भविष्यति। एकवाक्यानन्तरम् अर्थबोधो वयं भविष्यति यत् अनुपसर्जने स्त्रीप्रत्यये तदादि नियमो न। अन्यत्र स्त्रीप्रत्ययं विहाय सर्वत्र तदादि नियमो भविष्यति। अतः अत्र एक
उपसर्जनस्य एकम् उदाहरणं दत्तं वर्तते, एकम् अनुपसर्जनस्य उदाहरणं दत्तं वर्तते। उपसर्जनस्य उदाहरणमासीत् परमकारीश गन्धीपुत्रः, करीशस्य गन्धः, करीशगन्धः। करीशगन्धः नाम सुकेलू गोमय छाम जेने कन्या अडाई होय के स्थापेલું હોય છે કન્યા, એટલા માટે करीशस्य गन्धः, करीशगन्धः, करीशगन्धस्य इव गन्धः यस्य सः। करीशगन्धिः तदनन्तरम् अण् प्रत्यये आदिवृद्धौ इकारस्य लोपे शन् प्रत्यये कारीशगन्ध्य यङ्गश्च यगन्तं यङ् प्रत्यान्तं रूपमिदं वर्तते, यङ् प्रत्यान्तं रूपमिदं वर्तते। परमाचाशो कारीशगन्ध्या, परमकारीशगन्ध्या तस्याः नाम परमकारीशगन्ध्यायाः पुत्रः परमकारीशगन्ध्या पुत्रः। अत्र उपसर्जनं वर्तते। अतः अत्र शङ्खः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इति सूत्रम् अत्र प्रवर्तते। अतः परमकारीशगन्ध्या पुत्रः अनेन रूपमिदं भविष्यति यत् परमकारीशगन्धी पुत्रः। अनुपसर्जनस्य अस्याः परिभाषायाः उदाहरणं वर्तते अतिकारीशगन्ध्या पुत्रः। करीशस्य गन्धः, करीशगन्धः, करीशगन्धस्यैव गन्धः यस्य सः कारी ई प्रत्यये तदनन्तरम् आयाति अण् प्रत्यये शन् प्रत्यये कारीशगन्ध्या, कारीशगन्ध्याम् अतिक्रान्ता अतिकारीशगन्ध्या गन्ध्याया अतिकारीशगन्ध्यायाः पुत्रः अतिकारीशगन्ध्या पुत्रः। अतः अत्र उपसर्जनं वर्तते, अत्र उपसर्जनं वर्तते। सर्वो नाम कश्चित्, अत्र उपसर्जनं वर्तते। अतः अनुपसर्जने स्त्री प्रत्यये इयं न प्रवर्तते। अतः अत्र तदादि नियमो नास्ति इत्थमुक्त्वा अत्र